अस्मत्श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरं गुरुं टीकां सुहितां कुर्वे तर्कसङ्ग्रहदीपिकाम्। अद्य चिन्तनावसरः हेत्वाभासविषये अवशिष्टभागम्। इदानीं व्याप्यत्वासिद्धिविषये अस्माकं चिन्तनम् आरम्भम् आसीत्। तत्र ग्रन्थकारेण उक्तं व्याप्यत्वासिद्धिः सोपाधिकः इति। तदेव ग्रन्थकारेण मूले एवं रचितम् आसीत्। दीपिकायाम् उपाधिः चतुर्विधः: केवलसाध्यव्यापकः, पक्षधर्मावच्छिन्नसाध्यव्यापकः, साधनावच्छिन्नसाध्यव्यापकः, उदासीनधर्मावच्छिन्नसाध्यव्यापकः इति चतुर्विधम् इति उक्तम्। आद्यः आर्द्रेन्दनसंयोगः अस्माभिः दृष्टम्। आर्द्रः केवलसाध्यव्यापकः, तस्य उदाहरणम् अस्ति आर्द्रेन्दनसंयोगः। द्वितीयः पक्षधर्मावच्छिन्नसाध्यव्यापकः, तत्र उदाहरणं भवति वायुः प्रत्यक्षः प्रत्यक्षस्पर्शाश्रयत्वात् इति भवति। तृतीयः साधनावच्छिन्नसाध्यव्यापकः, तत्र तृतीयः प्रागभावः विनाशी जन्यत्वात् इत्यत्र जन्यत्वावच्छिन्न अनित्यत्वव्यापकं भावत्वम्। तदेव चतुर्थः उक्तं खलु, उदासीनधर्मावच्छिन्न साध्यव्यापकश्चेदेति। तत्र चतुर्थः प्रागभावः विनाशी प्रमेयत्वात् इत्यत्र जन्यत्व अवच्छिन्न अनित्यत्वव्यापकं भावत्वम्। अत्रापि एवमेव वर्तते, जन्यत्व अवच्छिन्न अनित्यत्वव्यापकम् इत्येव वर्तते अत्रापि। किन्तु तत्र वैलक्षण्यं किं वर्तते इति चेत् तत्र तु साधनावच्छिन्न साध्यव्यापकः भवति, अत्र उदासीनधर्मावच्छिन्न साध्यव्यापकः भवति इति ग्रहणीयं भवति। तदा यस्य साध्याभावः तदनन्तरं बाधः इति वर्तते खलु, तदा यस्य साध्याभावः प्रमाणान्तरेण निश्चितः सः बाधितः। यदा वह्निः अनुष्णः द्रव्यत्वात् इति आचार्यैः पाठितमेव अस्ति खलु, अनुष्णत्वं साध्यं भवति। अस्माकं वह्निः पक्षे भवति, अनुष्णत्वं साध्यं भवति द्रव्यत्वात् इति हेतुना। तदा अनुष्णत्वं साध्यं, किन्तु तदभावः उष्णत्वमेव। स्पार्शनप्रत्यक्षेन वानौ स्पृशामि चेत् स्पार्शनप्रत्यक्षेन उष्णत्वं प्रतीयते खलु, अतः प्रमाणान्तरेण एवम् उष्णत्वं गृह्यते इति कारणात् तत्र बाधितत्वं वर्तते। बाधितस्य लक्षणमाह यस्येति दीपिकायां वदति। एतं मूले तर्कसङ्ग्रहमूले वाक्यमस्ति, बाधितस्य लक्षणम् आह यस्येति। अत्र बाधस्य ग्राह्याभावनिश्चयत्वेन सत्प्रतिपक्षस्य विरोधिज्ञानसामग्रीत्वेन साक्षात् अनुमितिप्रतिबन्धकम् इति। बाधस्य ग्राह्याभावं भवति, प्रमाणान्तरेण गृहीतं भवति। ग्राह्याभावनिश्चयत्वेन सत्प्रतिपक्षे विरोधिज्ञानसामग्रीत्वेन अनुमितिप्रतिबन्धकं साक्षात् अत्र प्रसिद्ध्यति इति। इतरेषां परामर्शप्रतिबन्धकम्। एतत् बाधनिश्चये तत्प्रतिपक्षे विहाय अन्यत्र तु परामर्शप्रतिबन्धकत्वं वर्तते। तत्रापि साधारणस्य व्यभिचारभाववत्तया परामर्शं कथं प्रतिपद्यते इत्येतत् साधारणे व्यभिचार अभाववत्तया प्रतिपद्यते, विरुद्धे समानाधिकरण्य अभाववत्तया तत्र प्रतिपद्यते, व्याप्यत्वासिद्धस्य विशिष्टव्याप्ति अभाववत्तया तत्र सिद्ध्यते। असाधारण अनुपसंहारस्थलयोः व्याप्तिः संशयाधायकत्वेन, संशयं वर्तते इति कारणात्, निश्चयं नास्ति इति कारणात् तत्र व्याप्तेः व्याप्तिज्ञानस्य प्रतिबन्धकता वर्तते इति। आश्रय असिद्धस्वरूपसिद्धयोः पक्षधर्मताज्ञानप्रतिबन्धकत्वम् इति दीपिकायाम् उक्तम्। उपाधिस्तु व्यभिचारज्ञानद्वारा व्याप्तिज्ञानप्रतिबन्धकः। उपाधिः इदानीम् अस्माभिः पठितं खलु, आचार्यैः अपि पाठितं नास्ति। तत् उपाधौ तु व्याप्तिज्ञानद्वारा तदा व्यभिचारज्ञानद्वारा व्याप्तिज्ञानस्य प्रतिबन्धकं भवति इति। सिद्धसाधनं तु पक्षताविघटकतया आश्रयासिद्धे अन्तर्भवति इति प्राचीनाः वदन्ति। सिद्धसाधनं पक्षता विघटकतया आश्रयसिद्धे एव अन्तर्भूतम् इति। किन्तु नवीनाः किं वदन्ति, निग्रहस्थानान्तरं तत् अत्र नास्ति
इति वदन्ति इति दीपिकायाम् उक्तम्। इदानीं पठामः। प्रथम उपाधिः स्थलं दर्शितं तत्र पुस्तके केवलसाध्यव्यापकः। तत्र उदाहरणं दत्तं पर्वतः धूमवान् वह्निः इति। उपाधिः इत्युक्ते किं भवति? आचार्यैः पाठितमेव अस्ति खलु। साध्यव्यापकत्वे सति साधनाव्यापकत्वम् इति। पर्वतः धूमवान् वह्निः इति व्यभिचारस्थलम् अस्ति। तत्र आर्द्रेन्दनसंयोगः उपाधिः। यत्र यत्र धूमः तत्र तत्र आर्द्रेन्दनसंयोगः। एतत् धूमस्य व्यापकत्वं भवति। धूमः एव खलु तत्र साध्यं भवति, साध्यस्य व्यापकत्वं भवति। वह्निः तत्र हेतुरूपेण वर्तते। वह्नेः तु साधनायां तु व्यापकत्वं नास्ति। अतः आर्द्रेन्दनसंयोगः उपाधिः। यदा उपाधिः इत्युक्ते साध्यव्यापकत्वे सति साधनाव्यापकत्वम्। उपाधिव्यभिचारेण साध्यव्यभिचारम् अनुमानं तदा वह्निः धूमव्यभिचारी भवति। धूमव्यापक आर्द्रेन्दनसंयोगव्यभिचारित्वं वर्तते। अतः वह्निः धूमाभाववत् वृत्तिः इति व्यभिचारिज्ञानेन धूमाभाववत् आवृत्तिवह्निः इति व्याप्तिज्ञानं प्रतिबन्धकः भवति। तत्र द्वितीयः उपाधिः पुस्तके उक्तं, ग्रन्थे उक्तं पक्षधर्मावच्छिन्नसाध्यव्यापकः इति। तत्र उदाहरणं दत्तं वायुः प्रत्यक्षः प्रत्यक्षस्पर्शाश्रयत्वात् इति। अत्र बहिर्द्रव्यत्वावच्छिन्न प्रत्यक्षव्यापकम् उद्भूतरूपत्वम् इति ग्रन्थकारेण उक्तं। वायुः अत्र पक्षः। वायुधर्मः किं? बहिर्द्रव्यत्वम् इति वर्तते। तद्विशिष्टप्रत्यक्षत्वं कुत्र वर्तते? पृथिव्यां वर्तते, जले वर्तते, तेजसि वर्तते। तत्र उद्भूतरूपम् अस्ति इति साध्यव्यापकत्वं। प्रत्यक्षस्पर्शवत्वं प्रत्यक्षव्यभिचारी भवति। तत्र आत्माधिकरणे प्रत्यक्षरूपविषयत्वम् उद्भूतरूपवत्वे नास्ति। यद्यपि आत्ममनसंयोगे प्रत्यक्षविषयत्वं वर्तते, किन्तु उद्भूतरूपवत्वे नास्ति। तत्र साध्याभावाधिकरणे आत्मनि प्रत्यक्षरूपहेतुः अस्ति। साध्याभावाधिकरणे एव वर्तते इति व्यभिचारः। वारणार्थं पक्षधर्मः बहिर्द्रव्यत्वं तत्र ग्राह्यते। बहिर्द्रव्यत्वावच्छिन्नत्वं तत्र निवेशनीयं भवति। बहिर्द्रव्यत्वावच्छिन्न प्रत्यक्षविषयत्वव्यापकम् उद्भूतरूपवत्वे भवति। यद्यपि आत्माधिकरणे उद्भूतरूपत्वं नास्ति, तदापि तत्र तस्मिन् बहिर्द्रव्यत्वं नास्ति इति व्यभिचारः तत्र वारितः भवति। तृतीयः उक्तं साधनावच्छिन्न साध्यव्यापकः इति। प्रागभावः विनाशी जन्यत्वात् इति उदाहरणं। जन्यत्वावच्छिन्न अनित्यत्वव्यापकं भावत्वम्। अत्र साधनावच्छिन्न साध्यव्यापक उपाधिस्थले उदासीनधर्मावच्छिन्न साध्यव्यापक उपाधिस्थले जन्यत्वं प्रमेयत्वं च विनाशित्वव्यभिचारी भवति। भावत्व अभावत्ववज्जन्यत्वं सवृत्तित्वात् इति साध्यव्यभिचारः भवति। तत्र यद्यपि केवलविनाशित्वव्यापकत्वं भावत्वे नास्ति, हेत्वावच्छिन्न जन्यत्वावच्छिन्न विनाशित्वव्यापकत्वं भावत्वे वर्तते खलु। अतः भावत्व अनधिकरणं यद्यपि प्रागभावः, तस्मिन् जन्यत्वावच्छिन्न विनाशित्वं नास्ति इति तद्विपक्षः भवेत्। हेतुः प्रागभावे न याति तत्र। अतः जन्यत्वावच्छिन्न विनाशित्वाधिकरणं घटपटादिकं स्वीक्रियते चेत् तत्र घटाभावः, घटाभावे अनियोगिता निरूपित प्रतियोगिता निरूपित प्रतियोगितावन्निष्ठ अनियोगिताश्रयः प्रतियोगितायाः अभावः अप्रतियोगित्वमेव भावत्वस्य सिद्ध्यति। चतुर्थः उदासीनधर्मावच्छिन्न साध्यव्यापकः। प्रागभावो विनाशी प्रमेयत्वात् इति। जन्यत्वावच्छिन्न अनित्यत्वव्यापकं भावत्वम्। अत्रापि एवमेव अत्रापि एवमेव, किन्तु वैलक्षण्यम् अत्र साधनावच्छिन्नम्, अत्र उदासीनधर्मावच्छिन्नं तावदेव। अत्र विनाशित्वव्यापकं भावत्व उपादौ नास्ति। यतः भावत्व अनधिकरणे प्रागभावे विनाशित्वं वर्तते। अतः उदासीनधर्मः जन्यत्वम् अत्र स्वीक्रियते अस्माभिः। जन्यत्वावच्छिन्न विनाशित्वव्यापकत्वं भावत्वे वर्तते। जन्यत्व अवच्छिन्नं भवति चेत् तत्र व्यापकत्वं वर्तते। यद्यपि प्रागभावः भावत्व अनधिकरणमेव, किन्तु तत्र हेतुः अजन्यत्वात् नास्ति इति कारणात् तत्र वारणमपि भवति दोषस्य। काञ्चनमयपर्वतः वह्निमान् धूमात् इति आचार्यैः उक्तं खलु। एतत्तु पक्षे पक्षतावच्छेदकः अभावः आश्रयासिद्धः। अत्र पक्षतावच्छेदकधर्मस्य काञ्चनमयत्वस्य अभावः, अतः आश्रयासिद्धि दोषः। आश्रये एव
तत्र आश्रयं खलु पक्षतावच्छेदकाभावः काञ्चनमयपर्वतः एव पक्षतावच्छेदकस्य अभावः वर्तते इति कारणात् आश्रयस्य असिद्धिकारणात् आश्रयासिद्धिदोषः सिद्ध्यति पाषाणात्मकपर्वते काञ्चनमयविशेषणत्वाभावः काञ्चनमयत्वविशिष्टपर्वतत्वाभाववान् पर्वतः इति दोषज्ञानसमुद्भवे वह्निव्याप्य धूमवत् काञ्चनमयपर्वतः इति परामर्शस्य प्रतिबन्धकं तत्र भवति काञ्चनमयवह्निमान् पर्वतः धूमात् अत्र काञ्चनमयवह्निमान् साध्यं भवति पर्वतः पक्षः भवति धूमात् इति हेतुः अत्र साध्यं काञ्चनमयवह्निमान् खलु साध्यतावच्छेदकाभावात् काञ्चनमयत्वम् अत्र अवच्छेदकं न भवति इति कारणात् साध्यतायाः अवच्छेदकं नास्ति इति कारणात् साध्यतावच्छेदकाभावात् साध्यम् अतः साध्याप्रसिद्धिदोषः अद्य प्रसिद्ध्यति पर्वतः वह्निमान् काञ्चनमयधूमात् इति अन्यत् उदाहरणं पर्वतः पक्षः वह्निमान् साध्यं भवति किन्तु केन हेतुना काञ्चनमयधूमात् हेतुः काञ्चनमयत्वं वर्तते खलु तत्र काञ्चनमयत्वं तत्र अवच्छिन्नं न भवति अत्र हेतुतावच्छेदकं न भवति काञ्चनमयत्वाभाववत् धूमः हेतुतावच्छेदकाभाववान् धूमः भवति साधनाप्रसिद्धिदोषः हेतौ का अवच्छेदकं नास्ति इति साधनाप्रसिद्धिदोषः साध्याप्रसिद्धिदोषसत्त्वे व्याप्यवत्ता ज्ञानरूपपरामर्शः नैव सम्भवति व्याप्यवत्ता साध्याप्रसिद्धिदोषज्ञानं प्रतिबन्धकं तत्र भवति साधनाप्रसिद्धिदोषे काञ्चनमयधूमहेतुक व्याप्तेः ज्ञानमेव न सम्भवति साधनाप्रसिद्धिदोषज्ञानमेव तत्र प्रतिबन्धकः भवति यदि साध्याप्रसिद्धिः वर्तते खलु साध्याप्रसिद्धो यत्र साध्याप्रसिद्धिदोषं वर्तते चेत् तत्र व्याप्यवत्ता ज्ञानरूपपरामर्शः सम्भवति तस्य साध्याप्रसिद्धिदोषज्ञानमेव कारणं भवति अत्र साधनाप्रसिद्धिदोषमेव कारणं भवति इति आचार्यैः उक्तं धन्यवादाः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्